इमं पूर्णाहुतिं समर्पयामि नमः स्वाहा जगदम्ब विश्वपालिनी माता की विघ्नेश्वर भगवान की रुद्र भगवान की विष्णु भगवान की महालक्ष्मी माता की महाकाली माता की महासरस्वती माता की वेदपुरुष भगवान की ओम बसवधारा वाजेन मेजाधारा विष्णुलोके बिन्दमानोपतिष्ठत आज्येन जोधे तेजो वा आज्यं तेजोपदोद्धारा तेजदेवास्मे तेजोवरुन्धे धोकामावैवसोद्धारा कामानेवावरुन्धे लिङ्गामयेत प्राणानस्यान्नाद्यं वि पूर्णोऽमुहूर्तस्य मुहूर्तमस्कृत्यनुगृह्णन्तो एतस्य मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां मङ्गलार्ति मुहूर्तकाले सूर्यादीनां ग्रहाणाम् अत्यन्तानुकूल्यता फलतिर्भिरस्तु अधिनिर्ममुग्धस्थाः अनुमतिर्ममुग्धस्थाः तर्पेर्ममुग्धस्थाः देवतमिदप्रातावीः ॐ भगवस्वः చుట్టూ నాకు ప్రాగాధిపతి అదర్భలేవరి అక్కడ వేసి आगादिपरिस्तरणानन्तरे विसर्जयेतु ॐ भवस्वः पुनरग्निमलं कृत्य यस्वा हृदागीरिणामन्यमानः अमर्त्यं मर्त्यो जोहवीवि यादवेदो विदो अस्माभिः प्रजाभिरत्ने अमृतत्तमस्या यस्मै तगुं तपते जातवेदः पुरोगमध्ये गुणवस्योनम् अश्विनगुं सपुत्रिणं वीरवन्तं गोवन्तगं त्रयिन्नसदे स्वस्ति ॐ भवस्वः यज्ञेश्वराय नमः गन्धं पुष्पं धूपं दीपं नैवेद्यं भूर्भवस्वः